बालकों को लेकर के यहाँ जाए, यहाँ संस्कार संपन्न हो। नगरी अयोध्यासी रघुकुल सा घराना हो, नगरी हो अयोध्यासी रघुकुल सा घराना हो, चरण हो राघव के जहाँ मेरा ठिकाना हो, चरण हो राघव के जहाँ मेरा ठिकाना हो, नगरी हो अयोध्या से रघुकुल सा घराना हो, चरण हो राघव के जहाँ मेरा ठिकाना हो, चरण हो राघव के जहाँ मेरा ठिकाना हो। लक्ष्मण सा भाई हो, कौसल्या माई हो, लक्ष्मण सा भाई हो, कौसल्या माई हो, स्वामी तुम जैसा मेरा रघुराई हो, स्वामी तुम जैसा मेरा रघुराई हो, नगरी हो अयोध्या से रघुकुल सा घराना हो, चरण हो राघव के जहाँ मेरा ठिकाना हो, चरण हो राघव के जहाँ मेरा ठिकाना हो। जीवन की नैया हो, प्रभु राम खिवैया हो, जीवन की नैया में प्रभु राम खिवैया हो, राम कृपा मेरे सिर पर ही छैया हो, राम कृपा सिर पर ही छैया हो, नगरी हो अयोध्या से रघुकुल सा घराना हो, चरण हो राघव के जहाँ मेरा ठिकाना हो। चरण हो राघव के जहाँ मेरा ठिकाना हो, चरण हो राघव के जहाँ मेरा ठिकाना हो, चरण हो राघव के जहाँ मेरा ठिकाना हो, चरण हो राघव के जहाँ मेरा ठिकाना हो। यज्ञ नारायण भगवान की जय। अब यज्ञशाला के अंदर बैठे हुए भाई बहन सावधान हो जाए। पवित्रीकरणम। सभी आ जाए, एक एक चम्मच जल लें, बाएं हाथ में जल लें, दाहिने हाथ से ढकें, पवित्रता का भाव करें। ॐ अपवित्रः पवित्रो वा सर्वावसाङ्गतोऽपि वा या स्मरेत् पुण्डरीकाक्षं सर्वाभ्यन्तरः शुचिः। ॐ पुनात् पुण्डरीकाक्षः पुनात् पुण्डरीकाक्षः पुनातो चंदन धारणम्। पूजा की थाली से एक दूसरे के मस्तक में सम्मान पूर्वक तिलक करें। यहाँ से मंत्र बोला जा रहा है। ॐ चंदनस्य महापुण्यं पवित्रं पापनाशनम् आपदां हरते नित्यं लक्ष्मी तिष्ठति सर्वदा। लक्ष्मी तिष्ठति सर्वदा। रक्षासूत्रम्। जिनके हाथों में कलावा बंध गया उन्हें दोबारा नहीं बांधना है। जिन भाई बहनों के हाथ में कलावा नहीं बांधा है उनको कलावा दे दें। एक दूसरे का सहयोग करते हुए कलावा बांधो। ॐ व्रतेन दीक्षामाप्नोति दीक्षामाप्नोति दक्षिणां दक्षिणां श्रद्धामाप्नोति श्रद्धया सत्यमाप्यते श्रद्धया सत्यमाप्यते। गायत्री महामंत्राहुतिः। दोनों हाथ जोड़ें, वंदन करें, प्रार्थना करें। नमो अनंताय सहस्रमूर्तये सहस्रपादाक्षिशिरोर्भावे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारणे नमः सहस्रकोटि युगधारणे नमः। गायत्री मंत्राहुति। सभी की सद्बुद्धि की प्रार्थना, सभी के उज्जवल भविष्य की कामना के साथ श्रद्धा पूर्वक आहुतियाँ स्वाहा के साथ हवन सामग्री से समर्पित करें। गायत्री मंत्र साथ साथ। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो। भगवान की। अनिष्ट निवारणार्थम अभिष्ट संवर्धनार्थम मंत्राहुतिः। बहनों भाइयों ध्यान देंगे, हर किसी भाई बहनों के घर में ज्ञान की धारा पहुंचनी चाहिए। वो ज्ञान की धारा के रूप में परम पूज्य गुरुदेव द्वारा ने जो आज के मानव जीवन में कैसे सुख शांति प्राप्त हो, घर परिवार कैसे स्वर्ग जैसा बने, गुरुदेव ने साहित्य लिखा है। इसलिए यहाँ साहित्य स्टॉल लगा हुआ है। आप वहाँ से जो भी 10 रुपया, 20 रुपया, 50 रुपया, 100 रुपया जो श्रद्धा हो, आप वहाँ से साहित्य जरूर लेके जाएं। यहाँ आपको भोजन प्रसाद मिलेगा, लेकिन ज्ञान का प्रसाद आपको बाहर साहित्य स्टॉल लगा है। जरूर सभी भाई बहनों को कोई ना कोई अपना साहित्य अपने घर में लेके जाना है। आइए अब इसी भावना के साथ रुद्र भगवान को श्रद्धापूर्वक एक एक आहुति समर्पित करें। ओम पंचवक्त्राय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा। इदं रुद्राय नमः। सूर्य गायत्री मंत्राहुति। बोलिए सूर्य भगवान की जय। ओम भास्कराय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् स्वाहा। इदं सूर्याय इदं नमः। पूज्य गुरुदेव वंदना माता जी के लिए एक एक आहुति श्रद्धापूर्वक समर्पित करें। ओम प्रखर प्रज्ञाय विद्महे महाकालाय धीमहि तन्नः श्रीरामः प्रचोदयात् स्वाहा। इदं महाकालाय इदं नमः। ओम सजल सिद्धाय विद्महे महाशक्त्यै धीमहि तन्नो भगवती प्रचोदयात् स्वाहा। इदं महाशक्त्यै इदं नमः। भगवान राम राजा सरकार के लिए एक आहुति उनके पावन जन्म उत्सव पर समर्पित करें। ओम दाशरथये विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात् स्वाहा। इदं श्रीरामाय इदं नमः। महामृत्युंजय मंत्राहुति। सभी बच्चों का, बालकों का जो विद्यारंभ संस्कार हो रहा है या नामकरण संस्कार हो रहा है, जो भी संस्कार हो रहे हैं, उन सभी बालकों के दीर्घ जीवन के उज्जवल भविष्य की प्रार्थना के साथ हम लोग श्रद्धापूर्वक 3 आहुतियाँ देंगे। महाकाल से प्रार्थना करें ये बालक सभी संस्कारवान गुणवान बने और निरोग और स्वस्थ हों, ऐसी मंगल कामना के साथ आहुतियाँ प्रदान करें। और भी सभी भाई बहनों के कल्याण की प्रार्थना करते हुए सभी का जीवन मंगलमय हो, इस सद्भावना के साथ 3 आहुतियाँ महामृत्युंजय मंत्र के माध्यम से यज्ञ कुंड में समर्पित करें। बोले युगाधिपति महाकाल की जय। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृता स्वाहा। इदं महामृत्युंजयाय इदं नमः। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृता स्वाहा। इदं महामृत्युंजयाय इदं नमः। ॐ त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृता स्वाहा। इदं महामृत्युंजयाय इदं नमः। देवदक्षिणा पूर्णाहुतिः। अब सभी यज्ञशाला के अंदर अपने स्थान पर खड़े हो जाएं। जिनके पास गरी का गोला हो अथवा सुपारी हो अथवा कुछ ना हो तो हवन सामग्री लेकर के खड़े हो जाएं। यज्ञशाला के अंदर जो भाई बहन बैठे हैं हवन सामग्री लेकर खड़े हो जाएं। पूर्णाहुत होगी, हर पारी में पूर्णाहुत संपन्न कराई जाएगी, इसलिए दोबारा किसी को यज्ञ में नहीं बैठना है। एक बार पूर्णाहुत के बाद फिर आप लोग कहीं स्थान पाके बैठ जाएंगे। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ पूर्णादरविपरापत सुपूर्णा पुनरापत वस्वेन विक्रीणामः समुज्जग्वंसतद्रतो स्वाहा। ॐ सर्ववै पूर्णग्वं स्वाहा। ॐ सर्ववै पूर्णग्वं स्वाहा। अब दोनों हाथ जोड़ें, प्रार्थना करें। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुः सखा त्वमेव, त्वमेव। कर लिया है, यज्ञशाला को खाली कर दें और जो भाई बहन यज्ञ करना चाहे तो यज्ञशाला में प्रवेश करें। जब तक सभी लोग यज्ञ नहीं कर लेंगे तब तक यज्ञ होता रहेगा। और अपने जहाँ खाली स्थान हो वहाँ भाई बहन बैठ जाएं जिन्होंने यज्ञ कर लिया। यहाँ संस्कार हो रहे हैं बालकों के, विद्यारंभ, नामकरण, मुंडन आदि संस्कार यहाँ संपन्न किए जा रहे हैं। पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो। वस्तु अमोलिक दी मेरे सतगुरु, वस्तु अमोलिक दी मेरे सतगुरु, कृपा कर अपनायो। पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो, राम रतन धन पायो, राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो, राम रतन धन पायो, राम रतन धन पायो, राम रतन धन पायो। बोले यज्ञ नारायण भगवान की जय। जो हमारे भाई सूचना दे रहे थे, सूचना दें, जो भी सूचना देना चाहते हैं। लाओ मेरे को तो एक एक। सबसे पहले अव्यांश की थाली उठाएंगे और अव्यांश की मम्मी को बुलाएंगे। ब्रजेश दिशा, ब्रजेश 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 कुमार जी की लड़की है, वो लेके खड़े हो जाओ। तुम खड़ा खड़ा करेगा ब्रजेश दिशानी, उसकी मम्मी को खड़ा करो, बाकी के सब लोग बैठ जाओ। दिशानी कौन है? दिशानी की मम्मी किधर है? हाँ वही, थोड़ा आगे आओ, सामने इधर, हाँ इधर सामने खड़े रहो। देखिए ये आपके सामने जो बच्चों के नामकरण संस्कार कराए जा रहे हैं, इनकी पूजन हो चुकी है। अब हम थाली आपके सामने करेंगे तो दिशानी की मम्मी जी इन बच्ची को लेकर के बैठी हुई है, खड़ी हुई है। थोड़ा इनके लिए ताली बजाओ, थाली दिखाओ, थाली दिखाओ, थाली दिखाओ। अब मैं कुमारी बोलूंगा, कुमारी दिशानी, तो आप बोलोगे चिरंजीव हो, चिरंजीव हो, चिरंजीव हो, कुमारी दिशानी चिरंजीव हो, बोलो हाथ खड़ा करके, चिरंजीव हो। अब बोलोगे दीर्घायु हो, दीर्घायु हो, दीर्घायु हो, कुमारी दिशानी दीर्घायु हो, दीर्घायु हो, दीर्घायु हो। बस भाई साहब के पास भेज दो तो पुष्प डाल देंगे इसके मस्तक पर, पुष्प दे दो भाई साहब को, मंच पे चले जाओ। अब रघुनंदन जी पाटीदार जी का लड़का है अव्यांश, हाँ हाँ सामने चले जाओ, फूल दे दो भाई साहब को तो थोड़ा डाल देंगे। चलो अब ये रघुनंदन जी पाटीदार जी का लड़का है अव्यांश, इसके लिए ताली बजाएंगे। थाली सामने दिखाओ भैया पंकज जी। मैं बोलूंगा चिरंजीव अव्यांश, तो आप बोलोगे बुद्धिजीवी हो, बुद्धिजीवी हो, बुद्धिजीवी हो। भाई कुमार अव्यांश बोलो बुद्धिजीवी हो, बुद्धिजीवी हो। अब बोलोगे दीर्घायु हो, दीर्घायु हो, कुमार अव्यांश दीर्घायु हो, दीर्घायु। थोड़ा जोर से बोलो। कुमार अभ्यांश। दीर्घायु हो, दीर्घायु हो, दीर्घायु हो। बहुत सुंदर। भाई साहब के पास ले जाओ और बच्चों को आशीर्वाद दिलाओ। भाई साहब यदि नाम एक साथ बोल दें फिर आशीर्वाद दिलाना वो बेहतर रहेगा। पहले नाम सबके बोल देता हूँ, आप दो के तो हो गए। चलो आप तीसरा नाम है पवन कुमार जी की लड़की है, राघवी नाम है, राघवी, उनका खड़ी कर लो। हाँ, अब एक इनके अजय कुमार जी का लड़का है गर्वित, गर्वित वाली बहन जी खड़ी हो जाए बच्चों को लेके, लाइन से खड़ा कर लो इनको सबको, लाइन से खड़े हो जाओ। अब ये भाई लोग पुष्प लेके सब बच्चों को आशीर्वाद दे दें। हाँ, भाई लोग पुष्प ले। अरुण कुमार जी के पाटीदार जी की लड़की है पदम नयन, वो भी बच्चे को लेके, बच्ची को लेके खड़े हो जाएंगे। उधर मुंह कर लेना आप, बच्चे को लेके उधर मुंह करवा दो, इनका डायरेक्शन उधर करवा दो। हाँ, राहुल कुमार जी की लड़की, अरे राहुल कुमार जी की लड़की, वो भी लेके खड़े हो जाएं। राहुल कुमार जी की लड़की वृंदा, वो उनके थाली लेके उनके पास में खड़े हो जाओ। उधर उधर नाम करा दो। अरे सबका एक साथ करा देंगे तो नाम खड़े सब लाइन से खड़े करा दो आप सबको आशीर्वाद। अरे पवन कुमार जी की लड़की राघवी, अरे इससे ही काय के लिए बुला उनको। हाँ, पद्मनयन की मम्मी कौन है? अरे यार सुनती नहीं पड़ी तुम्हारे धोनी। पद्मनयन की वो दौलत राम जमा यार व्यवस्था। पद्मनयन के वो मम्मी को खड़े करो, इनको लाइन से खड़े करो। और बहन जी ने संकल्प लिया बाल संस्कार सलाह। हाँ, बाल संस्कार शाला। फिर वीडियो बनाओगे? राहुल की लड़की वृंदा, वृंदा की मम्मी को खड़ा करो। अच्छा हाँ होगी, अब हमें हाँ उधर करा दो। अरे बस ऐसे करा दो आप तो। हरिओम। कोई भी हो, हाँ यार उससे मम्मी मामा पप्पी को कोई दिक्कत नहीं। सुनील कुमार जी की लड़की ध्रुविका, हाँ एक मिनट, ध्रुविका। नीरज पाटीदार का लड़का कुशाग्र, उनको लेके बच्चों को लाइन से खड़ा कर लो सबको। राजेश जी की लड़की ईश्वरी, नीरज पाटीदार का लड़का कुशाग्र। अरे नीरज पाटीदार में है, क्या लिखना? चलो लाइन से लंबा खड़ा करो। अरे मम्मी हो या पापा हो, कोई भी हो, एक नाम। अरे इन्हें भाई साहब शैलेंद्र जी, शैलेंद्र जी भाई साहब ये क्या है समझो इसको, लिखो इसमें, जगह ही नहीं इसमें, यहाँ लिखो युग पिता अर्पित, इनका भी नामकरण संस्कार है। सभी लाइन से खड़े हो जाओ, इनका फोटो लो, इसके बाद में भाई साहब आशीर्वाद दे देंगे। लाइन से खड़े रहो। ये नहीं अभी वो जय लाइन से खड़े हो जाएं, हम यहाँ से मंत्र बोलेंगे और हमारे भाई सबको आशीर्वाद देंगे। यहाँ से हम लोग मंत्र बोलेंगे। चलो सब लाइन से खड़े हो जाओ अपनी अपनी थाली लेके। ये जितने लोग नामकरण वाले खड़े हैं ये सब लोग, और इनके लिए सब लोग जय घोष बोलेंगे। हाँ है। हाँ बस। ये जितने लड़के और लड़कियां हैं सबके लिए हम बोलेंगे कुमार और कुमारियां चिरंजीवी हो, चिरंजीवी हो, चिरंजीवी हो। सब लोग बहुत जोर से बोलेंगे, कुमार और कुमारियां चिरंजीवी हो, चिरंजीवी हो, चिरंजीवी हो, बोलो। चिरंजीवी हो, चिरंजीवी हो। हम आप बोलेंगे वापस तो आपको बोलना है दीर्घजीवी हो, दीर्घजीवी हो, दीर्घजीवी हो। कुमार और कुमारियां दीर्घजीवी हो, दीर्घजीवी हो, दीर्घजीवी हो। आइए स्वस्ति वाचन करें इनका मंत्र। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ओम शुक्लांबरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। बस अब इनको लेकर के यज्ञशाला में पहुंच जाओ, बैठना चाहो तो अपनी अपनी थाली। हाँ, जगह नहीं हो तो बाद में बैठ जाना। हाँ, अभी और पारी कराएंगे। बोले यज्ञ नारायण भगवान। अपने अपने बच्चों का नाम याद रखना। विद्यारंभ हो गया भाई साहब, विद्यारंभ संस्कार संपन्न हो गया। अरे भाई साहब विद्यारंभ हो गया, हाँ तो उनको भी आशीर्वाद दिलवा देंगे। चलिए पवित्रीकरणम। जो यज्ञशाला के अंदर भाई बहन बैठे हैं वो सावधान हो जाएं। एक एक चम्मच जल बाएं हाथ में रखें, दाहिने हाथ से ढकें, पवित्रता का भाव करें। यहाँ से मंत्र बोला जा रहा है। ओम पवित्रा पवित्रो वा सर्वावसांगतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सर्वाभ्यन्तरः शुचिः। ॐ पुनात् पुण्डरीकाक्ष, पुनात् पुण्डरीकाक्ष, पुनातु। चंदन धारणम। पूजा की थाली से रोली चंदन लें और एक दूसरे के अपने मस्तिष्क में तिलक करें। ओम चंदनस्य महापुण्यं पवित्रं पापनाशनम् आपदां हरते नित्यं लक्ष्मी तिष्ठति सर्वदा। रक्षा सूत्रम। जो नए भाई बहन बैठे हैं यज्ञशाला के अंदर उनको कलावा बांधना है। जिनके हाथों में कलावा बंधा दोबारा नहीं बांधना है। कलावा तोड़ के हाथों में दे दें और मंत्र के साथ एक दूसरे की सहायता करते हुए कलावा को बांधेंगे। ओम व्रतेन दीक्षामाप्नोति दीक्षयाप्नोति दक्षिणां दक्षिणां श्रद्धामाप्नोति श्रद्धया सत्यमाप्यते। ओम येन बद्धो बलि राजा दानवेन्द्रो महाबला तेन त्वां प्रतिबध्नामि रक्षे माचल माचल। दोनों हाथ जोड़ें, देव शक्तियों की वंदना करें, प्रार्थना करें। नमोऽस्तु सहस्रमूर्तये सहस्रपादाक्षिशिरोर्भावे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः। सहस्रकोटि युगधारिणे नमः। गायत्री मंत्राहुति। एक मिनट के लिए रुक जाएंगे बाबूजी। ये कर्णभेद संस्कार वाले जितने भी लोग हैं यहाँ मंच के सामने यहाँ आ जाओ। कर्णभेद जिनको कान छेद करना है वो हमारे जो क्या नाम पवन जी सोनी यहाँ आ चुके हैं। कर्णभेद संस्कार वाले जो भी बच्चे हैं बेटियां हैं वो जल्दी से यहाँ आ जाए, उनके पूजन के साथ में काम करा दिया जाएगा। आइए गायत्री मंत्र के माध्यम से सभी भाई बहन हवन सामग्री लेकर स्वाहा के साथ आहुतियां यज्ञ कुंड में समर्पित करें। गायत्री मंत्र साथ साथ। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। बोलिए सूर्य भगवान की जय। ओम रुद्र भगवान की जय। ओम पंचवक्त्राय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा। इदं रुद्राय इदं नमः। सूर्य भगवान की जय। ओम भास्कराय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् स्वाहा। इदं सूर्याय इदं नमः। बोले परम पूज्य सद्गुरुदेव की जय। परम वंदनीय माता जी की जय। एक एक गुरु जी माता जी के लिए श्रद्धा पूर्वक समर्पित करें। ओम प्रखर प्रज्ञाय विद्महे महाकालाय धीमहि तन्नः श्रीरामः प्रचोदयात् स्वाहा। इदं महाकालाय इदं नमः। ओम सजल श्रद्धाय विद्महे महाशक्त्यै धीमहि तन्नो भगवती प्रचोदयात् स्वाहा। इदं महाशक्त्यै इदं नमः। भगवान श्री राम के पावन जन्मोत्सव पर एक आहुति श्रद्धा पूर्वक भगवान राम को समर्पित करें। ओम दाशरथये विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात् स्वाहा। इदं श्री रामाय इदं नमः। महामृत्युंजय मंत्राहुति। बहनों भाइयों, आज बालकों के विद्यारंभ संस्कार हुए, मुंडन संस्कार हुए, नामकरण हुए, कर्ण छेदन भी हो रहे हैं। जिनके भी आज संस्कार हुए हैं बालकों के, उन सब की मंगलमय जीवन की प्रार्थना के साथ वो बालक स्वस्थ रहें, निरोग रहें, भविष्य उनका उज्जवल हो, बुद्धिमान हो, ऐसी भावना कामना के साथ हम लोग महाकाल से प्रार्थना करते हुए और 3 आहुतियाँ यज्ञ कुंड में समर्पित करेंगे। बोले युगाधिपति महाकाल की जय हो। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् स्वाहा। इदं महामृत्युंजयाय इदं नमः। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् स्वाहा। इदं महामृत्युंजयाय इदं नमः। ॐ त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् स्वाहा। इदं महामृत्युंजयाय इदं नमः। पूर्णाहुति। ये सभी भाई बहन जो यज्ञशाला के अंदर बैठे हैं वो यज्ञशाला में खड़े हो जाएं। हवन सामग्री, सुपारी, गरी गोला जो भी आपके हाथ में हो ले लें, कुछ नहीं तो हवन सामग्री ले लें और पूर्णाहुति संपन्न करेंगे। हर पारी में पूर्णाहुति संपन्न होगी। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते स्वाहा। ॐ सर्ववै पूर्णगुं स्वाहा। ॐ सर्ववै पूर्णगुं स्वाहा। ॐ सर्ववै पूर्णगुं स्वाहा। दोनों हाथ जोड़ें, प्रार्थना करें। ओम त्वमेव माता च पिता त्वमेव त्वमेव बन्धुः सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव। यज्ञशाला के भाई बहन यज्ञशाला के बाहर हो, जगह खाली कर दें। अब जो भाई बहन यज्ञ करना चाहते हो यज्ञशाला में प्रवेश करें, यज्ञशाला में प्रवेश करें। जो भाई बहन यज्ञ करना चाहते हैं यज्ञशाला में प्रवेश करें। खर्च न कूटे चोर न लूटे, खर्च न कूटे चोर न लूटे, दिन दिन बढ़त सवायो, दिन दिन बढ़त सवायो। पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो। धिम धिम रे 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 धिम धिम रे। पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो। सत की नाम खेवटिया सतगुरु, सत की नाम खेवटिया सतगुरु, सत की नाम खेवटिया सतगुरु। भव सागर तर आयो, भव सागर तर जायो। पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो। धिम धिम रे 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 धिम धिम रे। पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो। हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे। पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो। राम रतन राम रतन राम रतन धन पायो। बोले यज्ञ नारायण भगवान की जय। बहनों भाइयों, वो बच्चे बहुत सौभाग्यशाली हैं और वो उनके माता पिता परिवार के सदस्य सौभाग्यशाली, जिनके आज इस पावन 24 कुंडी यज्ञशाला में नवरात्रि के पावन पुनीत अवसर पर संस्कार संपन्न हो रहे हैं। विद्यारंभ संस्कार, अन्नप्राशन, मुंडन और कर्ण छेदन, और कल पुंसवन संस्कार हुए, दीक्षा संस्कार हुए। ये बहुत सौभाग्यशाली सब देवात्माएँ हैं। ये 21वीं सदी उज्ज्वल भविष्य की देवात्माएँ हैं। ये से बड़े होने के बाद इस अपने पूरे घर परिवार समाज राष्ट्र की उन्नति के लिए स्वर्गोत्तम वातावरण बनाएंगे। ऐसे सौभाग्य मानिए कि ये बच्चे आपके घर में आज संस्कारित हो रहे हैं इस पावन पुनीत अवसर पर। बोले यज्ञ भगवान की। अब यज्ञशाला के भाई बहन ध्यान दें, पवित्रीकरण की क्रिया होगी। एक एक चम्मच जल पवित्रीकरणम, एक एक चम्मच जल बाएं हाथ में रखें, दाहिने हाथ से ढकें। जो यज्ञशाला के अंदर भाई बहन बैठे हैं वो ध्यान दें, एक एक चम्मच जल बाएं हाथ में रखें, दाहिने हाथ से ढकें, पवित्रता का भाव करें। ओम अपवित्रः पवित्रो वा सर्वावसांगतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सर्वाभ्यन्तरः शुचि। ओम पुनात् पुण्डरीकाक्षः पुनात् पुण्डरीकाक्षः पुनातु। चंदन धारणम। पूजा की थाली से रोली चंदन लेकर के अपने मस्तिष्क में या एक दूसरे के मस्तिष्क में तिलक करें। ओम चंदनस्य महत्पुण्यं पवित्रं पापनाशनम् आपदां हरति नित्यं लक्ष्मी तिष्ठति सर्वदा रक्षासूत्रम्। जिन भाई बहनों के हाथ में कलावा नहीं बंधा है उन भाई बहनों को एक दूसरे के हाथ में कलावा बांधेंगे। बहनों के बाएं हाथ में, विवाहित बहनों के, भाइयों के, बच्चे बच्चियों के दाहिने हाथ में कलावा बांधा। ओम रतेन दीक्षामाप्नोति दीक्षायाप्नोति दक्षिणां दक्षिणां श्रद्धामाप्नोति श्रद्धया सत्यमाप्यते। ओम येन बद्धो बलि राजा दानवेन्द्रो महाबला तेन त्वां प्रतिबध्नामि रक्षे माचल माचल। दोनों हाथ जोड़ें, देव शक्तियों को प्रार्थना करें। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देवा त्वमेव सर्वं मम देव देवा। गायत्री मंत्राहुति। अब सभी भाई बहन जो यज्ञशाला के अंदर बैठे हैं हवन सामग्री लेकर के गायत्री मंत्र के साथ आहुतियां। एक मिनट भाई साहब, यज्ञ कुंड में समर्पित। एक मिनट थोड़ा सा। 3 नामकरण संस्कार आ रहे हैं तो चारों को खड़े हो गए। 4 नामकरण संस्कार और आए हैं तो मैं इनके नाम बोल रहा हूँ। ये वामिका नाम की लड़की है, इनके पापा का नाम राहुल है, हनीकेश इनके पिताजी का नाम योगेश जी है, और ओजस जो लड़का है इनके पिताजी का नाम अंकित है। और एक और कौन है जरा बताओ जल्दी। हितांशी नाम रामकृष्ण। ये चारों के नामकरण संस्कार है। यहाँ पर थालियां चारों बहनों के बच्चे के थालियां हाथ में दी जा रही है। जरा इनके लिए जोर से ताली बजा दो, जोर से ताली बजाओ। हाँ थोड़ी ताली बजाओ। अब ये चारों के नामकरण संस्कार के लिए जय घोषणा हो रही है तो आप बोलोगे चिरंजीवी हो, चिरंजीवी हो, चिरंजीवी हो। ये चारों बच्चों को हमेशा चिरंजीवी बने रहे, इसलिए आप चिरंजीवी चिरंजीवी बोले। कुमार कुमारियां चिरंजीवी हो, चिरंजीवी हो बोलो। चिरंजीवी पुष्प भी हाथ तो खड़े करो। कुमार कुमारियां दीर्घजीवी हो, दीर्घजीवी हो, दीर्घजीवी हो। चलो मंत्र बोल करके बाबूजी इनका स्वागत कर रहे हैं। बोलो बाबूजी मंत्र। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ओम शुक्लांबरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अब ये कर्णभेद संस्कार वालों का कान छेदन किया जा रहा है। अब ये यहाँ से निपटने के बाद यज्ञशाला में चले जाएंगे बाद में। हाँ करो बाबूजी। ये खड़ी धर्मों की काला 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 ब्लाउज पहन, उनका नाम लिख लें इस कागज में, इसमें लिख। हाँ आइए श्रद्धापूर्वक आहुतियाँ समर्पित करें गायत्री मंत्र साथ साथ। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। बोलिए रुद्र भगवान की जय। एक एक आहुत भगवान रुद्र के लिए रुद्र गायत्री मंत्र से समर्पित करें। ओम पंचवक्त्राय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा। इदं रुद्राय इदं नमः। बोलिए सूर्य भगवान की जय। एक एक आहुत सूर्य भगवान को समर्पित करें। ओम भास्कराय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् स्वाहा। इदं सूर्याय इदं नमः। परम पूज्य सद्गुरुदेव की जय। परम वंदनीय माता जी की जय। एक एक आहुत पूज्य गुरुदेव वंदनीय माता जी के लिए समर्पित करें। ओम प्रखर प्रज्ञाय विद्महे महाकालाय धीमहि तन्नः श्रीरामः प्रचोदयात् स्वाहा। इदं महाकालाय इदं नमः। ओम शरणसत्वाय विद्महे महाशक्तये च धीमहि तन्नो भगवती प्रचोदयात् स्वाहा। इदं महाशक्तये इदं नमः। भगवान राम के पावन जन्मोत्सव पर एक आहुति उनके लिए श्रद्धा पूर्वक समर्पित करें। ओम दाशरथय विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात् स्वाहा। इदं श्रीरामाय इदं नमः। महामृत्युंजय मंत्राहुति। सभी बालकों के जिनके संस्कार हो रहे, बहनों के जो पुंसन संस्कार हुए, भाइयों ने दीक्षा ली, यज्ञोपवीत कराया, और जो सभी भाई बहन आए हैं, सबके मंगलमय जीवन की प्रार्थना करते हुए उज्जवल भविष्य की कामना के साथ श्रद्धापूर्वक 3 आहुतियाँ महाकाल के लिए समर्पित करें। बोले युगाधिपति महाकाल की जय। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। इदं महामृत्युञ्जयाय इदं नमः। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। इदं महामृत्युञ्जयाय इदं नमः। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृता स्वाहा। इदं महामृत्युञ्जयाय इदं नमः। यज्ञनारायण भगवान की जय। अब कृपया ध्यान देंगे, जिनके बच्चों का अन्नप्राशन संस्कार हुआ है, वो बालक खीर रखे होंगे, उनके पास खीर होगी, हाथ उठाए। कहाँ अन्नप्राशन यज्ञशाला में जो बैठे, हाँ, उन्हें खीर की आहुति 5 डालनी है, और कोई भाई बहन अभी आहुतियाँ नहीं करेंगे। केवल जिन बालकों का अन्नप्राशन हुआ है उनकी 5 आहुतियाँ डाली जाएंगी। शेष भाई बहन थोड़ी देर बैठे रहेंगे। यहाँ से हम मंत्र बोल रहे हैं, स्वाहा के साथ खीर की आहुति डालेंगे। जिनका अन्नप्राशन संस्कार हुआ है वो ही माताएं बच्चे के नाम की आहुतियाँ डालेंगे, बाकी लोग बैठे रहेंगे। ओम देवीं वाचमनयन्त देवाः तां विश्वरूपा पशवो वदन्ति सा नो मन्द्रेष्णुर्जग्वं दुहाना धेनुर्वाग्मा सुस्तैषो स्वाहा। इदं वाचे इदं नमः। ओम देवीं वाचमजनन्त देवाः तां विश्वरूपा पशवो वन्दति सा नो मन्द्रेष्णुर्जं दुहाना धेनुर्वाग्मानुष सुष्टतैतो स्वाहा। इदं वाचे इदं नमः। ओम देवी वाचमनजनन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेष्णुर्जं दुहाना धेनुर्वाग्मानुप सुस्तैतो स्वाहा। इदं वाचे इदं नमः। ओम देवीं वाचं जनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेष्णुर्जं दुहाना धेनुर्वागस्पानुपसुस्तुप्तैतो स्वाहा। इदं वाचे इदं नमः। ओम देवीं वाचं जनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेष्णुर्जं दुहाना धेनुर्वागस्मानुसुस्तैतो स्वाहा इदं वाचे इदं न मम। अब बालक को यहाँ से हम मंत्र बोलेंगे, उसको 3 बार खीर खिलाइए। 3 बार खीर खिलाएंगे, जो आप प्रसाद के रूप में वो खीर आई है उसको 3 बार बालक को ग्रहण कराएं। जो अन्नप्राशन हो रहा बालक को खीर खिलाएं। यहाँ से हम मंत्र बोल रहे हैं। ओम अन्नपते अन्यस्य नो देहन्मीवस्य सुस्मिणः प्रपदातारं तारिस्कूर्यं नो देहि द्वपदे चतुष्पदे। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अब पूर्णाहुति संपन्न होगी। सभी भाई बहन अपने स्थान पर खड़े हो जाएं। यज्ञशाला के अंदर बैठे हुए भाई बहन खड़े हो जाएं। जो यज्ञशाला के अंदर बैठे हैं वो खड़े हो जाएं। पूर्णाहुति होगी। गरी गोला, सुपारी, हवन सामग्री जो भी वो अपने हाथ में ले लें, हवन सामग्री ले लें, पूर्णाहुति करेंगे। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यसे पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्णादर्विपरापते सुपूर्णा पुनरापते वस्नेव विक्रीणावहा इसमूर्जर्गं सत्कृतो स्वाहा। ओम सर्वं वै पूर्णगं स्वाहा। ओम सर्वं वै पूर्णगं स्वाहा। ओम सर्वं वै पूर्णगं स्वाहा। दोनों हाथ जोड़े प्रणाम करें। ओम त्वमेव माता च पिता त्वमेव त्वमेव बन्धुः च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देवा त्वमेव सर्वं मम देव देवा। अब ये भाई बहन जिन्होंने यज्ञ कर लिया है यज्ञशाला को खाली कर दें। जहाँ स्थान खाली हो वहाँ बैठेंगे। अब जो भाई बहन यज्ञ करने के लिए बाकी हैं वो यज्ञशाला में आ जाएं। जो भाई बहन यज्ञ करना चाहते हैं आराम से यज्ञशाला में आ जाएं, और जिन्होंने यज्ञ कर लिया वो यज्ञशाला को खाली कर दें। हरि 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 हरि। सजा दो घर को गुलशन सा अवध में राम आए हैं। सजा दो घर को गुलशन सा अवध में राम आए हैं। मेरे सरकार आए हैं अवध में राम आए हैं। मेरे सरकार आए हैं अवध में राम आए हैं। अवध में राम आए हैं। लगी कुटिया भी दुल्हन सी, लगी कुटिया भी दुल्हन सी, मेरे सरकार आए हैं। सजा दो घर को गुलशन सा मेरे सरकार आए हैं। सजा दो घर को गुलशन सा मेरे सरकार आए हैं। यज्ञशाला अभी खाली है, अभी हम आखिरी पारी कराएंगे। सभी भाई बहन बैठ जाएं। जो यज्ञ करने के लिए बाकी रह गए हैं वो बैठ जाएं। पधारो इनके चरणों को बहाकर प्रेम की गंगा। पधारो इनके चरणों को बहाकर प्रेम की गंगा। बहाकर प्रेम की गंगा। बिछा दो अपनी पलकों को, बिछा दो अपनी पलकों को, मेरे घर। सदा दोपहर को गुलशन सा मेरे सरकार आए हैं, मेरे सरकार आए हैं, अवध में राम आए हैं, मेरे सरकार आए हैं, अवध में राम आए हैं, अवध में राम आए हैं। लगे कुटिया भी दुल्हन सी, लगे।